इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान। ज्ञानोदय तीर्थ क्षेत्र की जो बात की तो कई बच्चों ने सबने, ज्ञानोदय तीर्थ क्षेत्र तो वैसे ही अंतरराष्ट्रीय क्षेत्र स्वतः ही है। और जब से मुनि सुब्रतनाथ भगवान आए हैं, पहला संसार का तीर्थ क्षेत्र है जो प्रतिष्ठा के पहले ही महा अतिशयकारी बन गया। जय हो। प्रतिष्ठा के पहले हर क्षेत्र प्रतिष्ठा होती है, प्रतिष्ठा के बाद फिर वर्षों निकलते हैं, फिर अतिशय बनता है। ज्ञानोदय की अभी प्रतिष्ठा हुई नहीं है। और संसार का सबसे बड़ा अतिशयकारी तीर्थ क्षेत्र इस समय ज्ञानोदय तीर्थ है। संसार का कह रहा हूं अतिशय में, क्योंकि सबसे बड़ी ऊर्जा और शक्तिमान भूगर्भ से प्राप्त मुनि सुब्रतनाथ भगवान ज्ञानोदय तीर्थ क्षेत्र नारेली में विराजमान। आज संसार की जितनी भी मूर्तियां हैं, सभी मूर्तियों से शक्तिमान, ऊर्जावान, अतिशयकारी मूर्ति इस समय ज्ञानोदय तीर्थ क्षेत्र में विराजमान है। और जब संसार की सबसे बड़ी अतिशयकारी एनर्जी वाली मूर्ति है और उस मूर्ति की तुम सेवा करते हो, तो इसे यानी इतना इतना कि संसार की सारी मूर्तियों की सेवा करना और ज्ञानोदय की एक मुनि सुब्रतनाथ की सेवा करना बराबर है। जय हो। संसार में जितनी मूर्तियां हैं सबकी सेवा एक तरफ निकाल लीजिए और ज्ञानोदय की अकेली मूर्ति की सेवा, सारी मूर्तियों पर अभिषेक करना संसार में और ज्ञानोदय तीर्थ क्षेत्र की मूर्ति का अभिषेक, सारे तीर्थ क्षेत्रों की शांति धारा करना और ज्ञानोदय तीर्थ क्षेत्र के मुनि सुब्रतनाथ भगवान की शांति धारा करना, ये कितना बड़ा महान अतिशय। यानी सबसे ज्यादा ताकत एनर्जी उसके पास है। सारे तीर्थों की मूर्ति की शांति धारा कर ली, सारे तीर्थों, और एक शांति धारा मुनि सुब्रतनाथ ज्ञानोदय तीर्थ क्षेत्र नारेली अजमेर की तो वो उसकी बराबर की ताकत रखती है, बल्कि उससे भी कई गुनी ताकत रखती है। ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं शं तं पं बं बं मं मं चिं चिं द्रां द्रां ध्रीं ध्रीं द्रावय द्रावय नमोरुते भगवते श्रीमते पवित्रतल्यनुचिति स तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्माप्तान् जनान् सर्वान् सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स। ॐ ह्रीं रं सुगन्धित बप्पु विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। जलन स्वामति स्वाहा। ॐ ह्रीं रं श्वेतरहित विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। जलन स्वामति स्वाहा। ॐ ह्रीं रं मलमूत्ररहित विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं हितमित वचन सहित विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं अतुलवल विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं श्वेतरक्त विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं अष्टाधिक सहस्रलक्षण विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं समचतुः विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं वज्रवशं नारद सहन विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं स्वेच्छता विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं आकाश गमन विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं चतुर्मुख विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं दयादृष्टि विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं उपसर्ग रहित विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन स्वामति नमः। स्वाहा। ॐ ह्रीं रं कबलाहार रहित विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं संपूर्ण कला विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं नक्केश वृद्धि रहित विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं अपलक दृष्टि विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं छाया रहित विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं सर्वभाषा विशेषणयुक्त श्री मुनिश्वतनाथ जलन जनेन्द्राय नमः। स्वामति स्वाहा। ॐ ह्रीं रं मैत्री भाव विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय जलन नमः। स्वामति स्वाहा। ॐ ह्रीं रं दिशा निर्मलता विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं हरम निर्मल आकाश विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम सर्व ऋतु फलित विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम निर्मल भूमि विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम स्वर्ण कमल विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम सुगंधित पवन विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम जय ध्वनि विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम गंधोदक वृष्टि विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम कंटक भूरहित विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम पंच आश्चर्य विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम धर्म चक्र विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम अष्टमंगल विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम अशोक वृक्ष विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम सिंहासन विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम भामंडल विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम छत्रत्रय विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम चतुष्षष्टि चामर विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम पुष्प वृष्टि विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम दुंदुभि विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम दिव्य ध्वनि विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं अनंत ज्ञान विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं अनंत दर्शन विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं अनंत सुख विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं अनंत बल विशेषणयुक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम अवधि ज्ञान बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम मन परे ज्ञान बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम केवल ज्ञान बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम बीज बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम कोष्ठ बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम पदानुशाणि बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम सभिन्न स्रोतत्व बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम दूर स्वादित्य बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम दूर स्पर्शत्व बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम दूर घ्राणत्व बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम दूरदर्शित्व बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम दूर श्रवणत्व बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम दश पूर्वित्व बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम चतुर्दश पूर्वित्व बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम अष्टांग महानिमित्त बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम प्रज्ञा श्रमणत्व बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम प्रत्येक बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम बाधित बुद्धि रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम अणिमा विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम महिमा विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम लघिमा विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम गरिमा विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम प्राप्ति विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम पराक्रम विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम ईशत्व विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम वाशित्व विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम अंतर्ध्यान विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम कामरूप विक्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम नभस्थलगामी चारण रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम जल चारण रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम जंघा चारण रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम फल पुष्पत चारण रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम अग्निधूम चारण रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम मेघधारा चारण रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम तंतु चारण रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम ज्योतिष चारण रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम मरुच्चारण क्रिया रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम उग्र तप रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम दीप्त तप रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम तप्त तप रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। ओम ह्रीं हरम महातप रिद्धि युक्त श्री मुनिश्वतनाथ जनेन्द्राय नमः। स्वामी स्वाहा। क्रीं क्लीं ऐं अरहं बं मं हं शं तं पं बं बं मं मं हं हं शं शं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते। ओम ह्रीं क्रों मं पापं खंडय खंडय जय जय दय दय पच पच पचय पचय। ओम नमो रं झं झीं छीं हं शा झं वं ह्रा या शा छां छीं छूं छे छै छौं छौं छं छा छीं ह्रां ह्रीं ह्रूं ह्रे ह्रौं ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते ठाठ अस्माकं परम पूजाचार्य श्री समय सागर जी महाराज, व्यापक समण श्री योग सागर, व्यापक समण श्री नियम सागर जी ज्ञानोदय तीर्थवतन, व्यापक समण श्री शुद्धा सागरादि समस्त राजत भारत मित्र आचार्य मुनियार का छुलक संघ समस्त आरोग्यार्थम श्री रस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्य सिद्धार्थम सर्वगमार्थम श्रीमद् भगवत हर सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमती क्षमता जी, प्रतिभा जी, ऐश्वर्य जी, स्वाति जी, पीहू जी, पूहू जी, सर्वांग जी, सिद्धार्थ जी, गौरव जी, आयनसी जी, भारत जी, प्रमोद जी, करणलता जी, अंकुर जी, अनुज जी, रूही जी, प्रिया जी, गर्भस्थ सुख रक्षार्थम अशोकनगर निवास समस्त परिवार के लिए मंगलमय श्रेष्ठ श्रीमती सरला जी, योगेश जी जैन, श्रीमती नीमा जैन, मनीष जैन, श्रीमती शालिनी जैन, सजल जैन, अनबी जैन, हर जैन, सगुन जैन, अभिरल जैन, अमित जैन, प्रीति जैन, भव्य जैन, धुन जैन, समस्त परिवार बड़ौद के लिए मंगलमय शुभकामना। श्रेष्ठ श्रीमान दयाचंद जी, महेंद्र कुमार जी, राजकुमार जी, सचिन जी, रत्नमंजरी जी, सौमिल जी, शिल्पी जी, संदेश जी, सुचि जी, समीर जी, समस्त परिवार पृथ्वी निवासना। श्रेष्ठ श्रीमती रूपा देवी जी, पुरुषोत्तम जी, इंदिरा जी, दिनेश जी, रेखा जी, कमलेश जी, कामना जी, प्रिंस जी, मीनल जी, प्रियंका जी, सौरभ जी, प्रिया जी, सौमिल जी, आयरा जी, अयान जी, पृथ्वी निवासना समस्त परिवार के लिए मंगलमय शुभकामना। श्रावक श्रेष्ठ श्रीमान अमन जी जैन, सर्विस में सफलता की मंगलमय शुभकामना। विवाह शीघ्र मंगल कामना। अमन जी के लिए बहुत बहुत शुभकामना। श्रीमान सुधीर कुमार जी, श्रीमती उर्मिला जी, हर्ष जैन, समस्त पर कल्याण मुंबई विदिशा निवासना। श्रेष्ठ अरविंद जी, श्रीमती बबीता जी, आरोग्यार्थम अंकुश जी, आरोग्यार्थम अंकुर जी के लिए विवाह में मंगलमय शुभकामना। दिल्ली निवासना अनिल जी, अर्चना जी, अरसू जी, गुड़गांव निवास समस्त पर श्रेष्ठ अनीता जी टडैया, विक्रम विशाल जी, NCA में सफलता के लिए मंगलमय शुभकामना। समस्त रुके कार पूर्ण मंगल कामना शुभकामना। यश जी, काकू जी, हार्दिक जी, प्रिंसी जी, नवीन जी, भावना जी, सुधीर जी, सुप्रिया जी, समस्त परिवार सफलता में, पढ़ाई में सफलता और समस्त कार्य में सफलता की मंगल। सागर निवासना समस्त जयंती परिवार अलवर के लिए बहुत बहुत मंगलमय शुभकामना प्रेषित करते हैं। श्रावक श्रेष्ठ श्रीमान पदम कांति जैन गति आरोग्यार्थम शीघ्र स्वाद लाभ की मंगलमय शुभकामना। श्रेष्ठ श्रीमान सुधीर जी, सुधीर जी, रितु जी, रवि जी, एकता जी, कुहू जी, पीहू जी, दिल्ली निवास समस्त सुशील चंद जी जैन, करण जी, विपिन जी, रीना जी, महिमा जी, महिम जी, गीतान जी, समस्त गतिया परिवार महिम के जन्मदिन की बहुत बहुत शुभकामना। कैलाश संजीव, सुषमा जैन की विवाह वर्षगांठ की मंगलमय शुभकामना। उपलक्ष्य में खुशी पलक विधि पंखुड़ी जैन, समस्त परिवार दिल्ली निवास आदित्य जैन जन्मदिन की मंगलमय शुभकामना। चंद्रशेखर जी, विराज जी, वर्षा जी, उदय गिरची जी, चितवाड़ समस्त परिवार पुणे के लिए बहुत बहुत मंगलमय शुभकामना। श्री शांति भट्टारक पाद प्रसादा सद्धर्म श्रीवला यु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म सशिष्य परस्वर्गा प्रजंतुना। ओम वृषभद श्री वर्धमान पर्यंत चतुर्विंशति अरंत भगवंता सर्वज्ञा परमंगल नाम दिया समस्त शांति परिवार मित्र सिद्धिं तन्वन्तु सद्धर्म कार्य मित्र सिद्धिं प्रच्छन्तुना। ओम नमरते भगवते श्रीमते श्रीमत् पासितंकराय श्रीमद् रत्नतरूपाय दिव्य तेजमूर्तये प्रभा मंडल मंडिताय द्वादश गण शतानन चतुर्थ सहिताय समोसरण केवल ज्ञान लक्ष्य शोभिताय अष्टादश षट्चत्वारि गुण सहिताय परमेष्टि परम पवित्राय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोक मही व्याप्तानंत संसार चक्र परिमर्दनानंत ज्ञान दर्शन भी सुखदाय तुलुक शंकराय सत्य ज्ञानाश ब्रह्म भरत फणा मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर्संगुप सर्ग विनाशनाय घाती कर्म शंकराय अद्राय अस्माकम श्रावक श्रेष्ठ श्रीमती क्षमता जी जैन, सिद्धार्थ जैन, प्रतिभा जैन, गौरव जैन, ऐश्वर्य जैन, स्वाति जैन, पीहू जैन, पीयू जैन, सर्वांग जैन, जैन, भरत जैन, प्रमोद जैन, किरणलता जैन, अंकुर जैन, अनुज जैन, रूही जैन, प्रिया जैन, प्रिया गर्भस्थ मंगलकामना गंजवर्षा अशोक नगरवासना पूरे परिवार श्रीमती सरला जी जैन, योगेश जैन, श्रीमती नीमा जैन, मनीष जैन, शालिनी जैन, सजल जैन, अनवी जैन, हर जैन, सगुन जैन, अविरल जैन, अमित जैन, प्रीति जैन, भव्य जैन, धुन जैन, समस्त परिवार बड़ौत के लिए बहुत बहुत मंगलमय शुभकामना। दयाचंद जी, महेंद्र कुमार जी, राजकुमार जी, सचिन जी, तत्मंजरी जी, सौमिल जी, शिल्पी जी, संदेश जी, सुचि जी, समीर जी, समस्त परिवार पृथ्वी कुमार श्रीमती रूपा देवी जी, पुरुषोत्तम जी, इंदिरा जी, दिनेश जी, रेखा जी, कमलेश जी, कामना जी, प्रिंस जी, मीनल जी, प्रियंका जी, सौरभ जी, प्रिया जी, सौमिल जी, आयरा जी, आयान जी, पृथ्वी उपन्यास समस्त परिश्रम देवेंद्र जी, ममता जी, रेखा जी, अशोक जी, मनोज जी, स्वातम संजय जी, मोनिका जी, स्वातम अभिषेक जी, रुचि जी, अंकित जी, सुचि जी, रजत जी, निधि जी, शोभित जी, विधि जी, मनीष जी, प्रज्ञा जी, पीयूष जी, पुष्पित जी, मुस्कान जी, समस्त और बिजनौर निवासना पूरे परिवार शुभकामना। आदित्य को जन्मदिन की मंगलमय शुभकामना। चंद्रशेखर जी, विराज जी, वर्षा जी, उदय गिरकर, चिंचवाड़ पुणे निवासना विक्रम जी जैन, बेंगलोर आरोग्यार्थम शीघ्रताम समस्त प्रकार की विघ्न बाधा निवारण। कैलाचंद जी, सुषमा जैन विवाह वर्षगांठ की मंगलमय शुभकामना। खुशी पलक विधि मंखुड़ी जैन, समस्त दिल्ली निवासन सुदेश जैन, सुधी जैन, रितु रवि, एकता कुहू, पीहू जैन, समस्त परिवार दिल्ली निवासना व्याधिम घनंतो व्याधिम घनंतो व्याधिम घनंतो। श्रीजन अभिषेक अस्माकं सेवकानां सर्वदोष रोग शोक भय पीड़ा विनाशनं भवतु। ओम नमृते भगवते प्रक्षिणा सिद्धोस्कर्मशाय दिव्य तेजमूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न प्रनाशनाय सर्वगपत्य विनाशनाय सर्पर्क छत्रभद्र विनाशनाय सर्वरिष्ट शांतिकराय। ओम राम ह्रीं ह्रूं रभुराज मम सर्वविघ्न शांतिं कुरु कुर्म सतुष्टिं कुरु कुर्म सपुष्टिं कुरु कुरु स्वाहा। मम कामं रति कामं बलि कामं क्रोधं पापं भैरं च अग्निवायुभयं सर्वशत्रुविघ्नं सर्वोपसर्गं सर्वविघ्नं राजभयं सर्वचतुर्दुष्टभयं सर्वसिंहादिभयं ग्रहभयं दोषव्याधिं डामरं च सर्वपरिमन्त्रं सर्वात्मघातं परघातं च सर्वशूलरोगं कुक्षिरोगं अक्षिरोगं शिरोरोगं जररोगं हृदयरोगं मधुरोगं कर्णरोगं पंकजरोगं कैंसर रोगं लंपी रोगं समस्त रोगं च सन्नर्मारे सर्वगजस्सुगो महेश्वारे सर्वासिधान विचुतो गुलपत्र पुष्प फलमारे राष्ट्रमारे सर्वक्रूर वैताल साखनी डाकनी भयानी सर्वेदनीयम सर्वमोहिनीयम सर्वास्तमारे अस्माकं श्रावक श्रेष्ठ श्रीमती समता जी, प्रतिभा जी, सिद्धार्थ जी, ऐश्वर्य जी, स्वाति जी, पीहू जी, पुहू जी, सरमांग जी, गौरव जी, एनसी जी, महाराज जी, प्रमोद जी, करणलता जी, अंकुर जी, अनुज जी, सुरूही जी, प्रिया जी, गर्भ सिद्ध मंगलवान गंज वर्षा दाशुकनगर पूरे परिवार शुभकामना। श्रेष्ठ श्रीमती अल्पना जैन सारंग कहनबड़ी नागपुर आरोग्यार्थम श्रीमती अल्पना सारंग के लिए स्वास्थ्य लाभ के लिए विशेष मंगलमय शुभकामना। अल्पना जी जैन स्वास्थ्य लाभार्थम सारंग कार्य नागपुर निवासना। श्रेष्ठी ज्ञानचंद जी, विजय जी, श्रीमती ऋतु जी, पारा जी, खुशी जी, हर्षी जी, दिल्ली निवासना समस्त परिवार मंगलमय शुभकामना। श्री कैलाश चंद जी, सुषमा जी, स्वास्थ्य लाभार्थम दिल्ली निवासना समस्त परिवार की शुभकामना। कमल कुमार जी, श्रीमती बीना जी, रोहित जी, सानू जी जैन, संभवी जैन, गया दिल्ली निवासना पूरे परिवार के लिए मंगल शुभकामना। आदित्य जैन जन्मदिन की मंगलमय शुभकामना। चंद्रशेखर जी, विराज जी, वर्षा जोतकर चिंचाण पुणे निवासना। कैलाश चंद जी, सुषमा जैन विवाह वर्षगांठ की शुभकामना। खुशी पलक विधि पंखुड़ी जैन, सुधीर जी, रितु जी, रवि जी, एकता जी, कुहू जी, पीहू जी, समस्त परिवार दिल्ली के लिए मंगलमय शुभकामना। अशुभ करजन दुखानी अशुभ करजन दुखानी अशुभ करजन दुखानी दुष्टजन तान मंत्र तंत्र दृष्टि मिष्टि छल छिद्र दोषान सर्व दुष्ट देव दाना भी नन्हा संयोग दोषान सरष्टकुली नाग जनित विश्रानी स्थावर जंगम वृश्चिक सर्पादि कर दोषान सर्व सिंहष्टपद के दोषान शत्वाटन विद्वेषन मोहन विचिगण दोषान ओम रे सभ्य श्री दिगंबर जन ज्ञानोदित छित नारी से प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाण करण सन्नत संपन्नार्थम चक्रम विक्रम सत्व तेजो बल सौरवीर शांति पूरा पूरा सर्जीवानंदन सर्जनानंदन सर्वव्यानंदन सर्वगोकुलानंदन सर्वराजानंदन सर्वग्राम नगर खेट करवट मट्टा पत्तण संभानंदन सर्वानंदनम कुरु कुरु स्वाहा। यत् सुखम त्रिश्लोकेषु व्याधिवर्षं वर्जितम अभ्यम च रोगं श्रेयस्तु विधेयते। श्री शांतिरस्तु श्रीमस्तु जयोस्तु नित्यम आरोग्यमस्तु। अस्माकं श्रावक श्रेष्ठ श्रीमती अल्पना सारंग जैन कान्हेड़ नागपुर आरोग्यार्थम शीघ्र स्वास्थ्यार्थम अल्पना जी के लिए स्वास्थ्य लाभ की मंगलमय शुभकामना। ज्ञानचंद जी, विजय जी, श्रीमती ऋतु जी, पारस जी, खुशी जी, हर्षी जी जैन दिल्ली निवासना परिवार के लिए मंगलमय शुभकामना। कैलाश चंद जी, सुषमा जी स्वास्थ्य लाभार्थम समस्त प्रकार के रोगणार्थम दिल्ली निवासना। कमल कुमार जी, बीना जी, रोहित जी, सानू जी, संबेबी जी जैन गया दिल्ली निवासना समस्त परिवार के लिए मंगलमय शुभकामना। और तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन्दानि सदा सन्तु सद्धर्म श्री बलायु आरोग्यैश्वर अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं अमर सेवसना विद्याण वृताणम रोम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं अमर सेवसना विद्याण वृताणम रोम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं अमर सेवसना विद्याण वृताणम रोम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं अमर सेवसना विद्याण वृताणम रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं अमर सेवसना विद्याण वृताणम रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं अमर सेवसना विद्याण वृताणम रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं अमर सेवसना विद्याण वृताणम रोम सर्व शांतिं कुरु कुरु स्वाहा। आयुर्वल्ली विलासम सकल सुफलदल्पम धीरम वीरम सर्वचित्कृतिं शुद्धिं वृद्धिं समृद्धि प्रदत्तचै प्रतापं कांतिं शांति समाधि वृतता जगमामुत्तमां शांतिधारा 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 संपूजकानां प्रतिपालकनमिति इंद्र समान तपोधनानां देशस्य राष्ट्र पुरस्सराज्ञा करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान।